इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधि तिवारी। आदौ मुख्याः वार्ताः। केन्द्रीय मन्त्रिमण्डलेन कृषकाणाम् आयाभिवर्धनाय सप्त उपक्रमाः सन्ति स्वीकृताः। गुजरातस्य साणन्दनगरे अर्धचालक संस्थां स्थापयितुं केन्स् सेमिकॉन् प्राइवेट लिमिटेड इत्यस्य प्रस्तावं मन्त्रिमण्डलेन अनुमोदितम्। अयं प्रस्तावः 63 शतकोटिरूप्यकाणां निवेशेन स्थाप्यते। तेलंगानाराज्ये केषुचित् भागेषु च जलप्लावनस्य स्थितिः गभीरा अस्ति। राज्ये प्रचण्डवृष्टेः कारणात् न्यूनातिन्यूनं 16 जनाः मृताः, प्रायः अर्धशताधिकाः जनाः प्रवाहिताश्च सन्ति। अपि च पेरिस पैरालम्पिक प्रतिस्पर्धायां नीतेशकुमारः च बैडमिण्टन क्रीडायां स्वर्णपदकं विजितवान्। तत्रैव डिस्कस थ्रो इति स्पर्धायां योगेश कथुनिया इत्यनेन रजतपदकं विजितम्। इदानीं वार्ताः विस्तरेण। गुजरातस्य साणन्दनगरे अर्धचालक संस्थां स्थापयितुं केन्स् सेमिकॉन् प्राइवेट लिमिटेड इत्यस्य प्रस्तावं मन्त्रिमण्डलेन अनुमोदितम्। जीवन्तस्य सेमीकण्डक्टर पर्यावरण व्यवस्थायाः विकासस्य उद्देशेन अयं निर्णयः कृतः अस्ति। प्रस्तावितः घटकः 63 शतकोटिरूप्यकाणां निवेशेन स्थाप्यते। अस्य घटकस्य क्षमता प्रतिदिनं 60 लाख चिप्स इति भविष्यति। अस्मिन् एकके उत्पादितानि चिप्स इत्येतानि विविधप्रकारकाणाम् उपयोजनानि पूरयन्ति। प्रधानमन्त्रिणा नरेन्द्रमोदिना श्वः ब्रुनेई सिंगापुर देशयोः 3-दिवसीय यात्रा आरभते। अद्य नवदिल्ल्यां प्रसारमाध्यमान् सम्बोधयन् सचिवः जयदीप मजुमदारः अवदत् यत् ब्रुयेन देशस्य सुल्तानस्य हाजी हसनल बोल्किया इत्यस्य आमन्त्रणे प्रधानमन्त्री सेप्टेम्बर मासस्य 3-4 च दिनाङ्के ब्रुयेन देशं गमिष्यति। सः अवदत् यत् भारतीय प्रधानमन्त्रिणः ब्रुयेन देशस्य एषा प्रथमा द्वैपाक्षिक यात्रा भविष्यति। भारत ब्रुयेन देशयोर्मध्ये राजनैतिक सम्बन्धस्य स्थापनायाः 40तमे वार्षिकोत्सवावसरे एषा यात्रा भवति। सचिवः मजुमदारः प्रोक्तवान् यत् यात्रायाः समये प्रधानमन्त्री मोदी ब्रुयेनी देशेन सह द्विपाक्षिक सम्बन्धस्य सहकारस्य च सर्वासु विषयिक चर्चासु भागं ग्रहीष्यति। अपि च सहयोगस्य नूतन क्षेत्राणाम् अन्वेषणमपि करिष्यति। श्री मजुमदारः उल्लिखितवान् यत् सुल्तान हाजी हसनल बोल्किया 1929 वर्षे 2000 वर्षे च भारतस्य राजकीय यात्रायां कृतवान्। 2000 वर्षे 2008 वर्षे च आसियान भारत स्मारक शिखर सम्मेलने अपि भागं गृहीतवान्। सः इत्यपि अवदत् यत् भारतं स्वस्य अंतरिक्ष कार्यक्रमे ब्रुनेई देशात् बहुमूल्यं समर्थनं प्राप्नोत्। रक्षाक्षेत्रे च द्विपाक्षिक सहयोगस्य अन्यः महत्वपूर्णः स्तम्भः अस्ति एषः देशः। सचिवः सूचितवान् यत् स्वस्य प्रवासस्य द्वितीये चरणे प्रधानमन्त्री स्वपक्षस्य लॉरेंस वोंग इत्यस्य आमन्त्रणे सेप्टेम्बर मासस्य 4-5 दिनाङ्के च सिंगापुर देशं गमिष्यति। प्रधानमन्त्री मोदी प्रायः 6 वर्षाणाम् अनन्तरं सिंगापुर देशं गच्छति। सः अवदत् यत् सिंगापुर देशः आसियान देशे भारतस्य बृहत्तमः व्यापार सहभागी देशो वर्तते। विदेशीय प्रत्यक्ष निवेशस्य प्रमुख स्रोतः च अस्ति। तेलंगाना राज्ये खम्मम महबूबाबाद इत्यादिषु सर्वाधिक प्रभावितेषु क्षेत्रेषु सूर्यपेट क्षेत्रस्य केषुचित् भागेषु च जलप्लावनस्य स्थितिः गभीरा एव अस्ति। राज्ये प्रचण्डवृष्टेः कारणात् अनेकेषु मण्डलेषु निम्नवर्तीषु क्षेत्रेषु जलाप्लावनं जातम्। इत्यस्मात् कारणात् राज्यसर्वकारः साहाय्य उपायान् प्रावर्तयत्। न्यूनातिन्यूनं 16 जनाः मृताः, प्रायः अर्धशताधिकाः जनाः प्रवाहिताश्च सन्ति। आम आदमी पार्टीति दलस्य विधायकः अमानतुल्ला खान इत्येषः अद्य दिल्ली वक्फ बोर्ड इत्यस्य नियुक्त्यां कथित अनियमिततायाः विषये प्रवर्तन निर्देशालयेन निगडितः। आप इत्यनेन दलेन प्रवर्तन निदेशालयस्य कार्यस्य निन्दा कृता।
प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रशासितप्रदेशे जम्मूकश्मीरे अद्य जम्मूप्रदेशे सुज्वान सेना शिविरस्य उपरि आततायिभिः कृताक्रमणात् एकः सैनिकः मारितः। अस्मिन् क्षेत्रे विशेषतः उच्चस्थानस्थेषु भवनेषु आक्रमणकारिणाम् अन्वेष्टुं बृहत् अन्वेषणकार्यम् आरब्धम् अस्ति। वायुनिरीक्षणार्थं ड्रोन्स् इत्येतानि उपयुञ्ज्यन्ते, अपि च अस्मिन् क्षेत्रे अधिकाः सुदृढोपकरणानि प्रेषितानि सन्ति। सैन्यस्य उपरि आततायिनाम् आक्रमणानां कारणात् जम्मूप्रदेशः पूर्वमेव उच्चसञ्चेतनायां वर्तते। सर्वोच्चन्यायालयेन अद्य पञ्जाब हरियाणा उच्चन्यायालयस्य पूर्वन्यायाधीशस्य नवाब सिंह इत्यस्य नेतृत्वे शम्भुसीमायां विरोधं कुर्वता कृषकाणां संकटं सौहार्दपूर्वकं समापयितुं समितिः संस्थापिता। न्यायमूर्तयोः सूर्यकान्त उज्ज्वल भुइयां इत्येतयोः पीठेन समितिम् एकसप्ताहाभ्यन्तरे एव प्रथमसम्मेलनं कर्तुं निर्देशो दत्तः। सर्वोच्चन्यायालयेन उक्तं यत् समित्या क्रमेण तेषां विषये विचारः करणीयः, कृषकाणां विषयेषु राजनीतिः न करणीयः इति। सर्वोच्चन्यायालयेन इति अपि उक्तं यत् कृषकाः स्वस्य शान्तिपूर्ण आन्दोलनानि वैकल्पिकस्थलानि प्रति स्थानान्तरयितुं स्वतन्त्रताः भविष्यन्ति। अम्बालानगरस्य समीपे शम्भुसीम्नि स्थापितान् अवरोधकान् एकसप्ताहाभ्यन्तरे निष्कासयितुं उच्चन्यायालयस्य आदेशं प्रत्याह्वानं कुर्वतः हरियाणा सर्वकारस्य याचनायाः विषये न्यायालयः श्रवणम् अकरोत्, यत्र विरोधं कुर्वन्तः कृषकाः 13 फेब्रुवरी दिनाङ्कात् शिबिरं कुर्वन्तः सन्ति। इस्राएल देशस्य गाजा क्षेत्रे बन्धकानां पुनरागमनाय सुरक्षायै च हमासेन सह युद्धविरामस्य विषये वार्तालापं कर्तुं प्रधानमन्त्री बेंजामिन नेतन्याहू वर्यस्य याचनां कुर्वन्तः ह्यस्तनादारभ्य सम्पूर्णे देशे सहस्रशः जनाः जनसभां विरोधं च कुर्वन्तः सन्ति। इस्राएल डिफेन्स फोर्सेस् इत्यनेन 6 बन्धकानां शवानाम् उद्धारस्य घोषणायाः अनन्तरं प्रातःकाले विरोधः समारब्धः। सम्पूर्णे रात्रौ विरोधः अनवर्तत। तेल अवीव नगरे एडीएफ इत्यस्य मुख्यालयस्य किर्या सैन्यस्थानस्य बहिः प्रदर्शनम् अभवत्। अपि च क्रीडावार्तायाम् अस्य वर्षस्य पेरिस पैरालम्पिक इत्यस्य 5मः दिवसः भारतस्य कृते सकारात्मकरूपेण आरभत, यतः देशस्य पैरा बैडमिण्टन थुलासीमती मुरुगेशन अन्यमम् एकं पदकं सुनिश्चितवती। मुरुगशेनन इत्येषा महिला एकल प्रतिस्पर्धायाम् अन्तिमं स्थानं प्राप्तवती। सा देशवासिनी मनीषा रामदास इत्येनं पराजय्य स्वस्थानं प्राप्तवती। अस्य विजयस्य अनन्तरं मुरुगशेन इत्येषा न्यूनातिन्यूनं रजतपदकं सुनिश्चितवती। सा अन्तिमस्पर्धायां चीनदेशस्य यांग ख्यूसिया इत्यनया सह स्पर्धिष्यति। उपान्त्यचक्रे पराजयानन्तरं रमादास इत्येषा डेनमार्क देशस्य कैथरीन रोसेंग्रेन इत्यनया सह कांस्यपदकाय स्पर्धां करिष्यति। तत्रैव डिस्कस् थ्रो इति स्पर्धायां भारतस्य योगेश कथुनिया इत्यनेन रजतपदकं विजितम्। आहत्य साम्प्रतं यावत् भारतस्य स्यूते 9 पदकानि समागतानि। नीतेश कुमारः च बैडमिण्टन क्रीडायां स्वर्णपदकं विजितवान्। अन्ते च मुख्यवार्ताः पुनरेकवारम्। केन्द्रीय मन्त्रिमण्डलेन कृषकाणाम् आयाभिवर्धनाय सप्तोपक्रमाः सन्ति स्वीकृताः। गुजरातस्य साणन्दनगरे अर्धचालक संस्थां स्थापयितुं केन्स् सेमिकॉन प्राइवेट लिमिटेड इत्यस्य प्रस्तावं मन्त्रिमण्डलेन अनुमोदितम्। इति वार्ताः।